कोटि समप्रभ अविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा मूषिकवाहन मोदक हस्तचामर कर्ण विलंबित सूत्र वामन रूप महेश्वर पुत्र विघ्न विनायक पाद नमस्ते गजाननं भूतगणादिसेवितं कपित्त जम्बू फलसार भक्षणं उमासुतं शोक विनाशकारणं नमामि विघ्नेश्वर पाद पंकजम् हरिः ओम सद्गुरुभ्यो नमः हरिः ओम. Today's speaker is Dr. Santosh Kumar Joshi. He is associate professor in the Sanskrit Academy in Hyderabad. He has done PhD and he has many publications to his credit. He has conducted many courses. He has edited 30 books and he has attended many seminars and he has organized many programs, national and state level programs. And he is very well known in Sanskrit circles in Hyderabad. एतस्य परिचयः अधिकजनानाम् अनावश्यकं भवति. अत्र पञ्चमहाकाव्यानां विशेषः इति तत्र सामाजिकपरिस्थितिः इति शीर्षकेन सः विद्यावारिधिं सम्प्राप्तवान्. उस्मानिया यूनिवर्सिटी उस्मानिया विश्वविद्यालय हैदराबादतः. इदानीं सन्तोष कुमारं प्रार्थयेऽहं कार्यक्रमं प्रारम्भं करोतु, प्रस्तुतिं ददातु इति. धन्यवादः. सभाये नमः. सर्वेभ्यः प्रणामाः. स्वागतम्. दोर्भिर्युक्ता चितभ्यः स्फटिकमणिमयीम् अक्षमालां दधाना हस्तेनेकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना वेदमयीं नादमयीं बिन्दुमयीं परमदोद्यदिन्दुमयीं यन्त्रमयीं तन्त्रमयीं प्रकृतिमयीं नौमि विश्वविकृतिमयीं. सभाये नमः. आभासीयपटले अत्र उपस्थितेभ्यः विद्वद्भ्यः, संस्कृत अध्यापकेभ्यः, संस्कृत अनुरागिभ्यः सर्वेभ्यः अपि स्वागतम्. अत्र आयोजकाः सन्ति रामनारायण महोदयाः. तेभ्यः धन्यवादान् समर्पयन् मदीयं विषयं प्रस्तोतुं. सर पर्मिशन् ददातु. तत्र प्रेजेंट करोतु. कर्तुं शक्यते खलु? शक्यते. भवतः सकाशे अस्ति खलु प्रेजेंट शेयर स्क्रीन इति एकं तत्र नुदतु तं. ओके ओके. शेयर स्क्रीन इति अस्ति. तत्र केवलं मेल द्वारा पठ्यते. यतोहि तत्र न भवतः प्रस्तुतिः मम सकाशे नास्ति. नो चेत् अहमेव यतोहि तत्र अत्र भवति खलु विण्डोस्. ओके. इदानीं शेयर स्क्रीन् इति अस्ति, पश्यतु. प्रेजेंट कृतं कृतं कृतं. दृश्यते खलु? ओके. अद्यतन विषयः वर्तते संस्कृतभाषायां पदनिष्पादनकला इति. यतोहि संस्कृत वाङ्मयं सर्वमपि वाङ्मये अत्र शब्दः आगच्छति भोः. अत्र म्यूट् कुर्वन्तु सर्वान्. अत्र शब्दः यः कोऽपि शब्दः आगच्छति. कीदृशः शब्दः? इतोपि इदानीमेव तत्र यः कोऽपि अन्यत् चेत् तर्हि सः शब्दः आगच्छति खलु. ओके.
दृश्यते वदतु दृश्यते किन्तु अग्रे न गच्छति तदेव तत् स्क्रोल् करणीयं तत्र तत्र यत्र उद्घाटितवान् तत्र पवर् पायिण्ट् मध्ये ओके स्क्रोल् ओके तथा ओके ओके इदानीं द्वितीयः दृश्यते खलु दृश्यते ओके ओके संस्कृतं नाम दैवी वाक् अन्वाख्याता महर्षिभिः इति दण्डिनः महाकवेः वाक्याधारेण संस्कृतभाषा देवभाषा अमरभाषा देववाणी अमरवाणी इत्यादि नामभिः श्रूयते संस्कृतवाङ्मयं वेद वेदांग पुराण इतिहासैः विविध शास्त्रैश्च समृद्धं वर्तते तथैव विभिन्न साहित्य प्रक्रियैः शब्दजाल विन्यासैश्च इयं भाषा नवनवोन्मेषतया राराजते एतेषां विशेष साहित्य प्रक्रियाणां सर्वेषाम् अपि शब्दजालः अत्यन्त प्रधानः भवति सन्तोषी तत्र स्लैड् शो इति अस्ति एकं बटन् अस्ति खलु अधः पश्यतु स्क्रीन् इतोपि दक्षिणे पार्श्वे आगच्छतु दक्षिणे पार्श्वे अधः स्लैड् सार्टर् इति अस्ति तत्र स्लैड् प्रेजेण्टेशन् इति अस्ति तद् नुदतु सम्पूर्णम् आगच्छति इतोपि लेफ्ट् किञ्चित् मध्ये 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 तस्य पार्श्वे एव तत्र वाल्यूम् बटन् अस्ति खलु तस्य पार्श्वे కింద కింద ఓకే అండి వచ్చింది ఓకేనా అక్కడ కాదు కింద చూడండి పవర్ పాయింట్ లోని మీరు అక్కడ కొద్దిగా కుడి వైపు రండి ఓకే దీంట్లో కింద కింద స్లైడ్ ప్రెజెంటేషన్ బటన్ ఉంది చూడండి ఒకటి ఇక్కడ 4 చుక్కలు ఒకటి కనిపిస్తున్నాయా 4 డబ్బాలు దానికి రెండో బటన్ కింద ఇట్లా దీంట్లో పీపీటీలో ఉంటున్నారా పీపీటీ దీంట్లోనే ఈ పవర్ పాయింట్ లోనే దీంట్లోనే మీరు మౌస్ అక్కడే కింద పెట్టారు చూడండి కానీ రైట్ సైడ్ అక్కడే రైట్ సైడ్ లో కమెంట్స్ ఉంది కదా కమెంట్స్ లేకపోతే రైట్ సైడ్ లో రండి కుడి వైపు రండి కమెంట్స్ ఉంది కదా కింద నోట్స్ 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 కదా కమెంట్స్ ఉంది కదా దాని కుడి వైపు రండి ఇంకా కుడి వైపు కింద అదే లైన్ లో చివరి బటన్ నోట్స్ కింద కింద ఒక్క నిమిషం అది వచ్చిందండి వస్తుంది కనబడుతుంది కదా కనబడుతుంది ఫుల్ స్క్రీన్ రావట్లేదు మీ దగ్గర వస్తుందా వస్తుంది వస్తుందంటే సరే కానివ్వండి క్యారీ ఆన్ ఓకే तत्र शब्दजालः अथवानां पदानां समूहः एव कोश इति नाम्ना व्यवह्रियते एतादृशकोशाः यास्कादारभ्य अद्यावधि शताधिकाः ग्रन्थाः अस्यां भाषायां दृश्यन्ते यतोहि तत्र प्राप्तकोशसङ्ख्यापेक्षया नष्टसङ्ख्या एव अधिकेति वक्तुं शक्यते यतोहि कोशस्य प्राधान्यं तत्र अस्माकं भाषायां कोशस्य प्राधान्यं वदन् तत्र अष्टाध्यायी जगन्माता अमरकोशो जगत्पिता इति कोशावान् आचार्यः इति तेलुगु भाषायां देशमैना चूडु कोशमैना चूडु इति इत्यादि वाक्यानि सर्वाण्यपि कोशस्य प्राधान्यं तत्र ज्ञापयन्ति अतः कोश ज्ञानं विना तत्र भाषायां पदानां परिचयार्थम् अवश्यं कोशस्य कोशाणां दर्शनं कोशाणां पठनम् अवश्यं करणीयम् इति ज्ञायते अत एव अस्माकं पाठशालासु बाल्यकाले अमरकोशस्य कण्ठस्थीकरणं तत्र विधिरूपेण कारयन्ति स्म इदानीमपि तत्र सः नियमः अनुवर्तते एव एवं प्रकारेण संस्कृतभाषायां एते कोशाः प्रधानतया द्विप्रकारकाः दृश्यन्ते पर्यायपदकोशाः एवं नानार्थकोशाः इति तत्र अमरकोशः वैजयन्तीकोशः हलायुधकोशः इत्यादयः पर्यायपदकोशाः इत्युच्यन्ते एवं नानार्थरत्नमाला विश्वकोशः नानार्थार्णवसङ्क्षेपः इत्यादयः नानार्थकोशाः भवन्ति एवमेव एकाक्षरकोशाः
द्विरूपकोशाः, त्रिरूपकोशाः, युगलकोशाः इत्यादयः अस्याः भाषायाः वैशिष्ट्यं वर्धयन्ति। एतादृश कोशाः बहवः संस्कृतवाङ्मये उपलभ्यन्ते। एवमेव तत्तत् शास्त्राणां प्रत्येकतया, यदि टेक्निकल् टर्म्स् इति वयं वदामः, शास्त्र सांकेतिकानि पदानि, तेषां सांकेतिकपदानां कोशाः प्रत्येकतया सन्ति। तानि ते च कोशाः एवं प्रकारेण दृश्यन्ते। अष्टाङ्गहृदयकोशः इति, क्रियाकोशः, अव्ययकोशः, उणादिकोशः, राजव्यवहारकोशः, धन्वन्तरिकोशः इत्यादि कोशाः। इदानीं तु अत्र आयुर्वेदसम्बद्ध आयुर्वेदपदानां परिचयार्थम् अष्टाङ्गहृदयकोश, अष्टाङ्गसङ्ग्रहस्थपदानां कृते पदानां सङ्ग्रहः अष्टाङ्गहृदयकोशः इति, क्रियाकोशः व्याकरणशास्त्रसम्बद्धः क्रियाणां कोशः इति, एवम् अव्ययकोशः अपि व्याकरणशास्त्रसम्बद्धः उणादिकोशः, राजव्यवहारकोशः इति तत्र राजनीतिशास्त्रकोशः दृश्यते। एवं धन्वन्तरिकोशः अत्यन्त सुप्रसिद्धः वर्तते आयुर्वेदे। एवं प्रकारेण एतादृशकोशाः शास्त्र पदानि, शास्त्रसाङ्केतिकपदानां कोशाः इत्युच्यन्ते। एवं कालक्रमेण द्विभाषा, त्रिभाषा, चतुर्भाषा, षड्भाषा कोशग्रन्थाः अपि ग्रथिताः सन्ति। इदानीं तत्र तेलुगु इंग्लिश, हिंदी संस्कृत, हिंदी इंग्लिश, इंग्लिश हिंदी संस्कृत इत्येवं प्रकारेण तत्र द्विभाषा, त्रिभाषा, चतुर्भाषा इत्यादि कोशाः दृश्यन्ते अस्माकं वाङ्मये। एवं भाषायाः कोशः प्राणभूतः इति भवति इत्यतः भाषाधिगमे कोशस्य प्राधान्यं महत्तरं वर्तते। कोशज्ञानं विना भाषायाः तत्र उपयोगं कर्तुं न शक्नुमः इति वक्तुं शक्यते। अतः कोशस्य प्राधान्यम् अत्यन्तं प्राधान्यं वर्तते इति वक्तुं शक्यते। तत्र कोशविषयः इदानीं पश्यामः। यतोहि पदानां समूह, पदस्य विषये तत्र वैयाकरणाः सुप्तिङ्गन्तं पदं, सुबन्तं तिङ्गन्तं च पदसमुद्यं स्यात् इति वैयाकरणाः अभिप्रयन्ति। तेषां मतानुसारं सुप्तिङ्गन्तं पदं, सुबन्तपदानि, तिङ्गन्तपदानि इति द्विप्रकारतया दृश्यन्ते। एवं नैयायिकाः वदन्ति शक्तं पदमिति। नैयायिकानाम् अभिप्रायः शक्तं पदमिति। शक्तेः निर्वचनं तर्कसङ्ग्रहे एव उक्तम् अस्ति। शक्तिः नाम अस्मात् पदात् अयमर्थो बोद्धव्यः इति ईश्वरसङ्केतितः शक्तिः इति उच्यते। अतः शक्तिः कथं सम्पाद्यते? शक्तेः ग्रहण उपायाः के इति तत्र सिद्धान्तमुक्तावल्याम् उक्तमस्ति। शक्तिग्रहं व्याकरणोपमान कोशाप्तवाक्यं व्यवहारतश्च वाक्यस्य शेषाद् विवृतेर्वदन्ति सान्निध्यतः सिद्धपदस्य वृद्धाः इति। एवं शक्तिग्रहण उपायाः एते निर्दिष्टाः सन्ति शास्त्रज्ञैः। व्याकरणं, कोशः, उपमानं, कोशः, आप्तवाक्यं, व्यवहारः, वाक्यशेषः, एवं पदसान्निध्यं, एवं वृद्धानां व्यवहारः, वृद्धानां प्रयोगाः इति वक्तुं शक्यते। एवं प्रकारेण सिद्धपदस्य अत्र पश्यन्तु। आप्तवाक्यं, व्यवहारः, वाक्यशेषः, विवृतिः, सिद्धपदसान्निध्यं, वृद्धाः इति। येषु शक्तिग्रहण उपायेषु अत्यन्त प्रधानेषु कोशः अन्यतमः वर्तते। एवं व्याकरणज्ञानं विना भाषां प्रयुक्तुं न शक्नुमः। अतः व्याकरण अत्यन्तं, यतोहि प्रथमो हि विद्वांसः वैयाकरणाः इति तत्र ध्वन्यालोके उक्तमस्ति। अतः व्याकरणं ज्ञानं विना भाषां प्रयुक्तुं न शक्नुमः। अत एव शक्तिग्रहण उपायेषु तत्र अद्यः उपायः वर्तते व्याकरणम्, अनन्तरं कोशः। एवं कोशः अन्यतमः वर्तते। एवम् अत्र कोशस्य प्राधान्यं विवृण्वन् तत्र एकः श्लोकः निर्दिष्टः वर्तते। कोशश्चैव महीपानां कोशश्च विदुषामपि उपयोगो महान्येष क्लेशस्तेन विना भवेत् इति। कोशः महीपानां तपि महाराजस्य धनकोशः, पंडितस्य शब्दकोशः अत्यन्त आवश्यकः इति उपर्युक्त प्रमाणेन
ज्ञायते। अतः महीपानां कोशः इत्युक्ते धनकोशः। इतोपि सप्ताङ्गेषु कोशः अन्यतमः वर्तते। कोशं धनं विना किम् अपि कार्यं कर्तुं वयं न शक्नुमः। अतः महीपानां राज्य पालनाय, राज्य सुस्थिरतायै एवं तत्र राज्य संरक्षणाय, प्रजा संरक्षणाय, प्रजा उपयोग कार्यक्रम निर्वहणाय इत्यादि कार्याणां करणाय अवश्यं धनकोशः आवश्यकः। अत एव सप्ताङ्गेषु कोशस्य स्थानं दत्तमस्ति। एवं महीपस्य महाराजस्य कोशः यथा प्राधान्यं भवति, प्रधानः भवति कोशः, तथैव पण्डितस्य अथवा आचार्यस्य अथवा भाषा प्रयोक्तुः अपि कोशः अत्यन्त प्रधानः विषयः, आवश्यकः विषयः इति अस्य श्लोकस्य प्रमाणेन ज्ञायते। अतः संस्कृतवाङ्मये ग्रन्थानामिव कोशग्रन्थानामपि संख्या अधिकैव। तेष्वन्यतमः तत्र एकं प्रत्येकतया इदानीं धनञ्जय नाममाला इति नाममाला कोशाधारेण तत्र उक्त पदनिष्पादनकला कथं वर्तते, तत्र तेन प्रमाणेन तत्र अन्यत्र अन्येषां पदानां निर्माणं कथं कर्तुं शक्यते इत्यादि विषयाः अग्रे तत्र स्पष्टानि अत्र अग्रे निरूपयिष्यन्ते। तत्र अनेके कोशाः सन्ति। तत्र तेषु धनञ्जय नाममाला इति अन्यतमः कोशः। अमरदत्तः, कात्यः, दण्डिः, धनञ्जयः, धनवन्तरिः, साधु, हेमचन्द्र, भोज इत्यादि विरचिता नाममाला इत्याख्याः कोशग्रन्थाः। नाममाला इति शब्देन तत्र अस्माकं वाङ्मये एतैः विरचिताः कोशग्रन्थाः अस्माकं वाङ्मये लभ्यन्ते। केचन न लभ्यन्ते अपि, किन्तु नामानि श्रूयन्ते। अतः यतोहि तत्र व्याख्यानेषु व्याख्याकाराः प्रमाणत्वेन प्रदर्शयितुं पदस्य निरूपणार्थं, तत्र पर्यायपद सूचनार्थं तत्र कोशानां निरूपणं, कोशानां प्रामाण्यं प्रदर्शयन्ति। अतः तत्र विभिन्नग्रन्थानां कृत व्याख्यानेषु एतादृशानां तत्र कोशानां कोशकर्तॄणां नामानि अस्माकं दृश्यन्ते। एवं तत्र अमरदत्तः, कात्यः, दण्डिः, धनञ्जयः, धनवन्तरिः, साधु, हेमचन्द्र, भोजः इत्यादि विरचिता नाममाला कोशग्रन्थाः कोशवाङ्मये दृश्यमानेपि केवलं भोजस्य, हेमचन्द्रस्य, धनञ्जयस्य नाममाला ग्रन्थाः एव उपलभ्यन्ते इदानीं वक्तुं शक्यते। यतोहि बहवः कोशग्रन्थाः नष्टाः। अतः भोजस्य नाममाला, हेमचन्द्रस्य नाममाला, धनञ्जय नाममाला एव इदानीं दृश्यन्ते अस्माकं संस्कृतवाङ्मये। अतः धनञ्जय नाममाला अस्माकं प्रस्तुतः विषयः। यतोहि एतस्य कोशस्य आधारेणेव इदं पदनिष्पादनकला कथं भवति इति तत्र निरूप्यते। एवं धनञ्जयेन स्वस्य द्विसन्धानकाव्ये प्रतिपादितविषयाधारैः अयं जैनमतानुयायी इति, अस्य पितुः नाम वासुदेवः इति, माता च श्रीदेवी, गुरुः दशरथः इति ज्ञायते। यतोहि महाकविरयं द्विसन्धान कविरिति नाम्ना प्रसिद्धिं लेभे। द्विसन्धानकविः इति तत्र अस्य अत्यन्त प्रसिद्धिः वर्तते। नाममालायां तत्र स्वविषय प्रस्तावनात्मकाः श्लोकाः एवं प्रकारेण दृश्यन्ते। प्रमाणमकलङ्कस्य पूज्यपादस्य लक्षणं द्विसन्धानकवेः काव्यं रत्नत्रयमपश्चिमम्। एवं कवेर्धनञ्जयस्येयं सत्कवीनां शिरोमणेः प्रमाणं नाममालेति श्लोकानां हि शतद्वयम्। अत्र शतद्वयम् इत्युक्ते 202 श्लोक 202 नाम 200 श्लोकाः सन्ति, किन्तु मूलग्रन्थश्लोकाः 200। एवं तत्र परिचयात्मकः एते
एतस्य श्लोकद्वयेन अस्माकं तत्र 202 श्लोकाः लभ्यन्ते। एवं कवेर् धनञ्जयस्य इयं सत्कवीनां शिरोमणेः अत्र उपरि अपि द्विसन्धानकविः इति अत्र अस्य बिरुदं वर्तते। एवं विभिन्नग्रन्थप्रमाणैः अयञ्च कविः 1123 एवं 1140 मध्यकाले आसीदिति नाममाला मध्यकाले नाममालाम् अरचयत् इति ज्ञायते। नाममालायां 200 श्लोकाः सन्ति। अस्य कवेः प्रशंसापरः परौ श्लोकौ एवं स्तः जाते जगति वाल्मीकौ शब्दः कविरिति स्मृतः कवि इति ततो व्यासे कवयश्चेति दण्डिनी इति। जाते जगति वाल्मीकौ शब्दः कविरिति स्मृतः कवि इति ततो व्यासे कवयश्चेति दण्डिनी। कवयः कवयश्चेति बहुत्वं दूरमागतं विनिवृत्तं चिरादेतत् कलौ जाते धनञ्जये इति। तत्र धनञ्जय प्रशंसापरः श्लोकः एवं विद्यते। एवं कवेः प्रशंसापरौ एतौ श्लोकौ द्वौ अपि तत्र ग्रन्थे अन्ते निर्दिष्टौ वर्तेते। एवं प्रकारेण तत्र धनञ्जय महाकवेः पाण्डित्यं तत्र व्यक्तिगत स्वकीय विषयाः एवं लभ्यन्ते अस्माकम्। एवं व्याख्यानं विना मूलकर्तृः अभिप्रायं वयं ज्ञातुं न प्रभवामः। अत एव तत्र व्याख्यानस्य वैशिष्ट्यम् अत्यन्तं वरीवर्ति। यतोहि काव्यानाम् अध्ययने शास्त्रग्रन्थानाम् अध्ययने एवं एतादृशकोशानाम् अध्ययने अपि व्याख्याग्रन्थाः अस्माकं अत्यन्त आवश्यकाः इति वक्तुं शक्यते। यतोहि तत्र अमरकोशस्य 50 व्याख्यानि सन्ति। एवमेव तत्र विभिन्न कोशानां विभिन्न व्याख्याग्रन्थाः अस्माकम् उपलभ्यन्ते। तत्र मूलश्लोकान् आधारीकृत्य शब्दानां व्युत्पत्तिः शब्दनिर्वचनानि एवं प्रकारेण तत्र व्याख्यानां साहाय्येन मूलकर्तृः तत्र मूलानां मूलग्रन्थ शब्दानां तत्त्वं वयम् अवगन्तुं प्रभवामः। नो चेत् तत्र मूलकर्तृः अभिप्रायं वयं ज्ञातुं न प्रभवामः। अत एव तत्र इतोपि काव्यानामपि रघुवंशादिमहाकाव्यानाम् अनन्तरं तत्र ब्रह्मसूत्रादिग्रन्थानां भाष्यग्रन्थाः एवं काव्यानां व्याख्यग्रन्थाः एवं प्रकारेण दृश्यन्ते अस्माकं वाङ्मये। अतः व्याख्यातारः अत्यन्त तत्र महान् उपकारकाः भवन्ति अस्माकं संस्कृतविषये संस्कृतमातृषाणां तत्त्वज्ञानं प्राप्तुम्। अतः यतोहि तत्र पदच्छेदः पदार्थोक्तिः विग्रहो वाक्ययोजना आक्षेपस्य समाधानं व्याख्यानं पञ्चलक्षणम् इत्येवं प्रकारेण व्याख्यानस्य लक्षणानि उक्तानि सन्ति। एवं प्रकारेण तत्र व्याख्यान चक्रवर्ती इति बिरुदं प्राप्य पदवाक्यप्रमाणपारावारपादीना म्यूट कुर्वन्तु कृपया। एवं प्रकारेण तत्र व्याख्यान पदवाक्य प्रमाण पारावारपारीना महामहोपाध्याय इत्यादि बिरुदैः विराजमानः व्याख्यान चक्रवर्ती उपाधिमपि प्राप्य विराजमानः संस्कृतभाषायां मल्लिनाथः। अतः मल्लिनाथ व्याख्यानानि अत्यन्त सुप्रसिद्धानि वर्तन्ते साहित्यग्रन्थानां।
एवं तत्र काव्यानां विशेषतया काव्यानाम् अलङ्कारशास्त्राणां न्यायशास्त्रादि ग्रन्थानामपि वेदादिग्रन्थानामपि ते व्याख्यानम् अकुर्वन् अतः ते व्याख्यानचक्रवर्तिरिति नाम्ना संस्कृतभाषायाम् अत्यन्त सुप्रसिद्धिं प्रसिद्धिं लेभे एते महाशयाः। एवं प्रकारेण तादृश व्याख्यातृपरम्परायां तत्र अयम् अन्यतमः वर्तते अमरकीर्तिमहोदयः। अतः धनञ्जयनाममालायाः भाष्यम् अमरकीर्तिमहोदयः अलिखत्। अयञ्च व्याख्याता स्वविषयान् भाष्यान्ते एवं प्रास्तावयत् इति श्रीमदमरकीर्तिना त्रैविद्येन सेन्द्रवंशोत्पन्नेन शब्दवेधसा कृतायां धनञ्जयनाममालायां प्रथमकाण्डं व्याख्यातम् इति एवं प्रकारेण अन्ते विद्यते तत्र पुष्पिका ग्रन्थान्तपुष्पिके पुष्पिकाधारेण तत्र अमरकीर्तिमहोदयस्य विषयान् वयं ज्ञातुं प्रभवामः। अयञ्च महोदयः 1450 and तत्र एवं प्रकारेण 51 इति अत्र किञ्चित् व्यत्यासः 50-51 इति शताब्दमध्यकालीनः इति ऐतिहासिकानाम् अभिप्रायः। एवं तत्र अमरकीर्तिमहोदयस्य परिचयः। इदानीं ग्रन्थपरिचयं तत्र कुर्मः। ग्रन्थस्य परिचयं कुर्मः। तत्र नाममालायां 200 श्लोकाः सन्ति इति धनञ्जयः इतः पूर्वम् उक्तं दृष्टवन्तः खलु वयं। ग्रन्थान्ते अगदत् अयञ्च ग्रन्थः प्रथमवारं 12 कोशसङ्ग्रहे प्रकाशितः वर्तते। ग्रन्थोऽयम् इंडिया आफीस् ग्रन्थालयस्थ मातृकाधारेण प्रकाशिते इति तत्र सूचितं वर्तते। अत्र शब्दसङ्कीर्णनिरूपणं, शब्दसङ्कीर्णप्ररूपणं, शब्दविस्तीर्णरूपणम् इति त्रिविधविभागेन अस्ति इति ग्रन्थान्तरैः ज्ञायते। तत्र न निरूपितं, किन्तु एवं प्रकारेण शब्दसङ्कीर्णनिरूपणं, शब्दसङ्कीर्णप्ररूपणं, शब्दविस्तीर्णप्ररूपणम् इत्येवं प्रकारेण त्रिविध विभागेन अस्ति इति ग्रन्थान्तरैः ज्ञायते। तत्र धनञ्जयनाममाला अमरकीर्तिविरचिता भाष्योपेता भारतीय ज्ञानपीठ काशीद्वारा 1950 तमे वर्षे प्रकाशितः वर्तते। अस्मिन् 200 मूलश्लोकाः कविविषयपराः श्लोकत्रयम् आहत्य 300 श्लोकाः 203 श्लोकाः सन्ति। एवं ग्रन्थेऽस्मिन् द्वितीयखण्डे अनेकार्थनाममाला इत्यनया शीर्षिकया 44 श्लोकाः सन्ति। अनेकार्थनिघण्टुः इत्यनया शीर्षिकया 153 श्लोकाः सन्ति। ग्रन्थान्तपुष्पिका एवं वर्तते। महाकवि श्री धनञ्जय कृते निघण्टु समये शब्द संकीर्णे अनेकार्थ प्ररूपणो द्वितीय परिच्छेदः। अस्य अमरकीर्तेः भाष्यं नास्ति, यतोहि द्वितीय भागस्य अमरकीर्तेः भाष्यं नास्ति, पूर्वभागस्य एव वर्तते। एवं एकाक्षर नाममालाप्यस्य अत्र 19 श्लोकाः सन्ति। द्वितीयः वर्तते धनञ्जय निघण्टुः इति आंध्र टीका सहितं तेलुगु टीका सहितम् इति नाम्ना अयं कोशः वाविल्ल रामशास्त्रुलु एंड सन्स् तत्र चिन्नपुर्यां वर्तते। अत्यन्त प्रसिद्धा इयं संस्था। तत्र तया संस्थया 1949 तमे वर्षे प्रकाशितः। अस्मिन् ग्रन्थे परिच्छेदद्वयं वर्तते। प्रथमे 198 श्लोकाः सन्ति, द्वितीये 50 श्लोकाः सन्ति। एवं प्रकारेण नाममाला ग्रन्थाः तत्र नाममाला ग्रन्थानां परिचयः एवं दृश्यते। एवं इदानीं तत्र ग्रन्थकर्तृः परिचयः जातः, एवं ग्रन्थ व्याख्यातृ परिचयः अपि जातः, ग्रन्थस्य परिचयः अपि जातः। सः ग्रन्थः कस्मात् तत्र कस्याः संस्थायाः प्रकाशनम् इति एतादृशविषयाः एतावत्पर्यन्तम् अस्माभिः ज्ञाताः। इदानीं तत्र पदयोजन, यतोहि पदयोजन प्रक्रिया कथं वर्तते इति पश्यामः।
अत्र धनञ्जयः नाममालायां पदनिरूपणविषये प्रत्येकविधिम् अनुसृतवान्। एकस्य पदस्य पर्यायपदानि निर्दिश्य तेषां पर्यायपदानाम् अन्यस्य पदयोजनेन नूतनपदं भवति इति। सा प्रक्रिया इति इदानीं यतोहि कथमस्ति तस्य सा प्रक्रिया इति अत्र पश्यन्तु। एकं पदं भवति, अत्र कान्सेप्ट् अपि अग्रे पश्यामः। एकं पदं भवति, तस्य पदस्य अन्येन पदेन सह योजनं भवति, अतः अनयोः द्वयोः योजनेन एकं नूतनं पदं निष्पद्यते। एवं प्रकारेण अत्र पश्यन्तु, भूमेः पर्यायपदानि वर्तन्ते धनञ्जय नाममालायां। भूमिर्भू पृथिवी पृथ्वी गह्वरी मेदिनी मेदिनी मही धरा वसुंधरा धात्री क्षमा विश्वंभरा मणि वसुधा धारिणी क्षोणी क्ष्मा धरित्री क्षितिश्चक्कुः कुंभिनी कुंभिनी लोर्वराची राचोर्वि गौर्जगति वसुमत्यपि इत्येवं प्रकारेण श्लोकद्वये भूमेः पर्यायपदानि निर्दिष्टानि वर्तन्ते। तत्र पश्यन्तु, अधः भूमिः भूः पृथिवी पृथ्वी गह्वरी मेदिनी मही धरा वसुंधरा धात्री क्षमा विश्वंभरा अवनिः वसुधा धरणी क्षोणी क्ष्मा धरित्री क्षितिः कुः कुंभिनी इला उर्वरा उर्वी गौः जगति वसुमती इति 27 भूमिवाचकपदानि प्रोक्तानि सन्ति। एवं प्रकारेण भूमिवाचकपदानि नाममालायां 27 वर्ड्स् अत्र उपलभ्यन्ते, अस्माकं पदानि उपलभ्यन्ते। अत्र पश्यन्तु, पदं निर्दिष्टं वर्तते। अनन्तरं योजना प्रक्रियाम् अत्र अस्मिन् श्लोके निर्दिशति धनञ्जयः। तत्पर्यायधरः शैलः, तत्पर्यायपतिः नृपः, तत्पर्यायरुहः वृक्षः, शब्दमन्यञ्च योजयेत्। अत्र पश्यन्तु, तत्पर्यायः इत्युक्ते भूमिशब्दस्य इदानीं 27 यानि पदानि निर्दिष्टानि वर्तन्ते, तेषां पदानां धर इति शब्दप्रयोगेन शब्दयोजनेन किं भवति? शैलः पर्वतवाचकपदानि निष्पद्यन्ते इति वदति। इदानीं भूमि इतः पूर्वम् उक्तं खलु, भूमिपर्यायवाचकपदैः धर इति पदयोजनेन पर्वतवाचकपदानि आगच्छन्ति। अत्र पश्यन्तु, भूमिधरः भूधरः पृथिवीधरः पृथ्वीधरः गह्वरीधरः मेदिनीधरः महीधरः धराधरः वसुन्धराधरः धात्रीधरः क्षमाधरः विश्वंभराधरः अवनिधरः वसुधाधरः धरणीधरः क्षोणीधरः क्ष्माधरः धरित्रीधरः इत्येवं प्रकारेण इदानीं 27 पर्वतवाचकपदानि तत्र पर्वतवाचकपदानि भवन्ति। एवं भूमि पर्यायवाचकशब्दे शब्दानां धर इति शब्दस्य योजनेन पर्वतवाचकपदानि सर्वाणि 27 पदानि तत्र निष्पद्यन्ते। अत्र द्रष्टुं शक्नुमः। नेक्स्ट्, एवं अत्र पश्यन्तु, धर इति एकः शब्दः। द्वितीयः शब्दः वर्तते पतिः इति। अग्रे न गच्छति, न यतोहि अगमे आगतवान् आगच्छति। पतिशब्दः न परिवर्तितं, नेक्स्ट् स्लैड् न परिवर्तितं। तत्र पवर् पायिण्ट् मध्ये स्क्रोल् करणीयं भवति। पवर् पायिण्ट् मध्ये कृतमस्ति। एंटर बटन। एंटर बटन भवति किल, एंटर कोड इदानीं दृश्यते खलु? न अग्रे न गतम्। ओके ओके इदानीमेव आगतम्।
ओके एतत् सर्वम् एतावत्पर्यन्तम् उक्तं खलु तत् सर्वं जानन्ति खलु पदयोजनप्रक्रिया एतत् सर्वं दृष्टं खलु न न इदानीमेव दृष्टं पूर्वं न आसीत् ओ तथा अत्र पश्यन्तु पदयोजनप्रक्रिया एतावत्पर्यन्तम् एवमेव उक्तमस्ति तत्र भूमिवाचकपर्यायपदानि एतानि सर्वाणि 27 पदानि अत्र द्रष्टुं शक्नुवन्ति भवन्तः सर्वेपि तत्र भूमिः भूमि पृथिवी पृथ्वी एवं प्रकारेण एतावत्पर्यन्तम् उक्तानि खलु एतानि पदानि अत्र 27 पदानि सन्ति अत्र इदानीं किं कुर्मः अत्र पदयोजनप्रक्रिया कथम् उक्तः इत्युक्ते तत्र अत्र पश्यन्तु अयं च श्लोकः अत्यन्तप्रधानः तत्पर्यायधरः नाम भूमिवाचकपर्यायपदानां धर इति शब्दयोजनेन शैलः पर्वतवाचकशब्दाः भवन्ति अत्र एकः अत्र भूमिधरः यतोहि धरशब्दयोजनेन भूमिधरः भूधरः सर कृपया म्यूट कुर्वन्तु कस्य ओके भूमिधरः भूधरः पृथ्वीधरः पृथ्वीधरः एवं प्रकारेण तत्र भूमिवाचकपर्यायपदानां सर्वेषां 27 पदानां धर इति शब्दयोजनेन इदानीं पर्वतवाचकपदानि एवं दृश्यन्ते एवं 27 पर्वतवाचकानि पदानि निष्पद्यन्ते एवं अत्र श्लोके पश्यन्तु तत्पर्यायपतिः द्वितीयः शब्दः वर्तते पतिशब्दः इदानीं भूमिवाचक पदानि 27 पदानि सन्ति तेषां 27 पदानां पति शब्दयोजनेन राजवाचक शब्दाः सर्वेपि उत्पद्यन्ते अत्र पश्यन्तु भूमिपर्यायवाचकैः पतिशब्दयोजनेन राजवाचकानि पदानि आगच्छन्ति भूमिपतिः भूपतिः पृथिवीपतिः पृथ्वीपतिः गह्वरीपतिः मेदिनीपतिः महीपतिः धरापतिः वसुन्धरापतिः धात्रीपतिः क्षमापतिः विश्वम्भरापतिः अवनीपतिः वसुधापतिः एवं प्रकारेण 27 संख्याकानि राजवाचकपदानि निष्पन्नानि सन्ति अत्र पश्यन्तु पुनः श्लोकं पुनः व्यागच्छामः तत्पर्याय रुहः इदानीं भूमिवाचकशब्दानां रुहशब्दयोजनेन वृक्षवाचकशब्दाः निष्पन्नानि भवन्ति अत्र पश्यन्तु भूमिरुहः भूरुहः पृथिवीरुहः पृथ्वीरुहः गह्वरीरुहः मेदिनीरुहः महीरुहः धरारुहः वसुन्धरारुहः धात्रीरुहः एवं सर्वे एतानि सर्वाणि 27 संख्याकानि पदानि वृक्षवाचकपदानि निष्पन्नानि दृश्यन्ते तत्र पश्यन्तु एवं भूमिवाचकपदानि 27 तेषां 27 संख्याकानां पदानाम् आदौ धरशब्द संयोजनेन पर्वतवाचकपर्यायपदानि 27 संख्याकानि निष्पन्नानि द्वितीयः भूमिवाचकपर्यायशब्दानां धर इति शब्दयोजनेन 27 पर्वतवाचकपदानि निष्पन्नानि एवमेव भूमिवाचकशब्दानां रुह इति शब्दयोजनेन वृक्षवाचकानि पदानि 27 संख्याकानि निष्पन्नानि सन्ति एवमेव तत्र योजयितुं शक्यते अत्र पश्यन्तु अस्य कान्सेप्ट् मूलतत्त्वम् एवं प्रकारेण वर्तते पदम् एकं पदं भवति इदानीं तु भूमि पदं स्वीकृतम् अस्माभिः सम्बद्धं पदं यतोहि अन्यानि नाम यतोहि सम्बद्धं पदं योजयति चेदेव तत्र सार्थकं पदं निष्पद्यते नो चेत् भिन्न यः कोऽपि तत्र यं कमपि शब्दं स्वीकृत्य तत्र योजनं क्रियते चेत् तर्हि तथा न लभ्यते अतः तत्र निर्दिष्टं पदं सार्थकं पदं योजयति चेदेव एतादृशानि पदानि निष्पद्यन्ते अस्माकं तत्र अस्माभिः कृत्वा प्रयोक्तुं शक्यते
एवं तत्र कान्सेप्ट् नियमः एवं वर्तते आदौ भूः पदं तत् सम्बद्धं पदं धर पति रुह एतावत्पर्यन्तम् अस्माभिः दृष्टं खलु धर पति रुहं द्वयोः संयोजनेन नूतनशब्दः निष्पन्नः अभवत् भूधरः भूपतिः भूरुहः एवं प्रकारेण अत्र पुनः इदानीं भूशब्दस्य पर्यायवाचकपदानि स्वीकृतानि एवं तत्र पर्यायपदं धात्री इदानीं पर्यायपदानि अस्माभिः सर्वाणि स्वीकृतानि खलु तत्र तेषां पर्यायपदानां संयोजनेन धरा धरः पतिरुहः धात्रीधरः धात्रीपतिः धात्रीरुहः इत्येवं प्रकारेण तत्र नूतनपदानि निष्पन्नानि भवन्ति इति एतत् तत्र नियमः एवं प्रकारेण निरूपितः वर्तते धनञ्जयेन नाममालायाम् यतोहि अयं च विषयः अत्यन्तप्रधानः विषयः तत्र धनञ्जयेन निर्दिष्टः वर्तते एवं प्रकारेण तत्र एवं तत्र नाममालायां कानिचन पदानि निर्दिष्टानि सन्ति अत्र तानि सर्वाणि अत्र द्रष्टुं शक्नुवन्ति भवन्तः अग्निपर्याय सूनुः सेनानी अग्निपर्याय सूनुः सेनानी नम वह्निपुत्रः अग्निसूतः इति एवं अघपर्याय जयी जिनः यतोहि जैनमतः जनमेतानुयायी इति कृत्वा अत्र अघपर्याय जयी जिनः दुरितजयी अघहरः कलिलनाशकः इति एवं अदिति शब्दात् परं सुतपर्याय योगे देवनामानि आगच्छन्ति यतोहि आदितेया दिविषदो देवा अदिति नन्दनः इति अमरकोशे उक्तमस्ति खलु अदिति सुतः अदिति पुत्रः अदिति सूनुः एवं अदिति शब्दात् परं सुतपर्यायवाचक पदेन देवनामानि सर्वाणि आगच्छन्ति इति तत्र अत्र श्लोकसंख्यां अनन्तरं निर्दिष्टं वर्तते 56 अत्र श्लोकः एवं आदितेया दिविषदा देवा एवं प्रकारेण तत्र अमरकोशे निर्दिष्टं वर्तते अतः अदिति शब्दस्य परम् अदिति शब्दस्य सुतपर्याय योजनेन देवनामानि सर्वाणि आगच्छन्ति उदाहरणार्थम् अदितिपुत्रः अदितिसूनुः अदिति एवं प्रकारेण सूनुः पुत्रः कुमारः एवं प्रकारेण संयोजयितुं शक्नुमः नेक्स्ट आकाशपर्यायः पर्यायगः इति इदानीं खः खगः इति वयं खे गच्छति इति खगः खेन खम् आकाशं खे आकाशे गच्छति इति खगः इति खगशब्दस्य व्युत्पत्तिः एवं विहगः विहङ्गो हि विहङ्गमः अनि अमरम् एवं विहगः यतोहि विहायसि आकाशे गच्छति इति विहगः इति एवं आकाशपर्यायगः खगः पक्षिवाचकपदानि एवं प्रकारेण आगच्छन्ति आकाशपर्याय चरः एवं चरशब्देनापि खेचरः खेचराः भूचराः इति वयं वदामः खलु भूमौ चरन्ति इति भूचरः चरति इति भूचरः खेचरति इति खेचरः खेचराः पक्षिणां खे ये गच्छन्ति तेषां सर्वेषामपि खेचराः खेचरशब्दं प्रयोक्तुं शक्नुमः अतः वियच्छरः व्योमचारी व्योमचरः नभोगामी एवं प्रकारेण चरशब्दप्रयोगेन अत्र अर्थः नभोगामी नभसि यः गच्छति सः नभोगामी अतः आकाशपर्यायचरः खेचरः इति वियच्छरः इत्यादि शब्दाः आगच्छन्ति एवं अत्र पश्यन्तु काष्ठादिनामतः परं पालप्रयोगे गजप्रयोगे अम्बरप्रयोगे च दिक्पालनामानि आगच्छन्ति इति काष्ठ काष्ठ इदानीं तत्र वर्तन्ते खलु पालप्रयोगः दिग्गजाः वर्तन्ते अष्टदिग्गजाः वर्तन्ते खलु पालशब्दप्रयोगेन गजप्रयोगे अम्बरप्रयोगे च दिक्पालकनामानि काष्ठपालः दिक्पालः इदानीं दिग्गजः काष्ठा गजः दिग्गजानाम् ऐरावत पुण्डरीक वामन कुमुदोञ्जर पुष्पदन्त सार्वभौम सुप्रतीकाख्य दिग्गजाः इति तत्र अमरकोशे निर्दिष्टम् ऐरावतः पुण्डरीको वामनो वामनः कुमुदोञ्जनः
पुष्पदन्तः सार्वभौम सुप्रतीकाख्यदिग्गजाः वाटि एतेषां भार्या तत्र पत्न्यानां नामानि अपि तत्र निर्दिष्टानि वर्तन्ते अतः तत्र दिक्पालकानां दिग्गजः काष्ठगजः एवं प्रकारेण भवन्ति एवं काष्ठाम्बरः दिगम्बरः इति दिक् दिगम्बरः योगिनां नामानि आगच्छन्ति अमरशब्दप्रयोगेन एवं कायपर्यायरहितः कायशरीररहितः अस्ति खलु तस्य अनङ्गः इति नाम मन्मथस्य अपरं नाम अनङ्गः अङ्गरहितः इत्यर्थः शरीररहितः इत्यर्थः कन्दर्पोदर्पकोऽनङ्गः कामः पञ्चशरस्परः इति अमरकोशः अतः अनङ्गः नाम देहरहितः अमूर्तिः मूर्तिरहितः इत्येवं प्रकारेण दृश्यन्ते एवं कार्मुकपर्यायकोटिः अटनी कार्मुककोटिः धानुष्ककोटिः धनुष्कोटिः एवं चापकोटिः इति तत्र धनुर्विषये तत्र कोटिशब्दप्रयोगः दृश्यते एवं किरणवाचिभ्यः पूर्वं शीतशब्दप्रयोगेन चन्द्रनामानि आगच्छन्ति अत्र पश्यन्तु किरणः शब्दः वर्तते तत्र शीतशब्दप्रयोगेन चन्द्रनामानि आगच्छन्ति शीतकिरणः शशिरांशुः हिमकरः हिमांशुः एवं प्रकारेण तत्र चन्द्रनामानि आगच्छन्ति किरणवाचिभ्यः परम् उष्णशब्दप्रयोगेन सूर्यनामानि उष्णदीधितिः उष्णमरीचिः तीक्ष्णकरः एतानि सर्वाण्यपि सूर्यस्य नामानि भवन्ति एवं कृष्णपर्यायपुत्रः मन्मथः तत्र कृष्णसुतः पुरुषोत्तमात्मजः शौरितनयः एवं प्रकारेण तत्र कृष्णपर्यायवाची शब्दाः तत्र निर्दिष्टाः सन्ति एवं गङ्गानदीश्वरः सिन्धुः सिन्धु गङ्गानदीश्वरः गङ्गानद्याः ईश्वरः यः भवति तस्य सः सिन्धुः त गङ्गापतिः भागीरथीधवः मन्दाकिनी वल्लभः एवं प्रकारेण दृश्यन्ते एवं चित्तपर्यायहारी मनोहरं चित्तपर्याय चित्तहारी हृदयहारी मानसहारी चेतोहारी एवं प्रकारेण आगच्छन्ति मनोहराणि दृश्याणि जाङ्गलपर्याय प्रियः राक्षसः मांसप्रियः जाङ्गलप्रियः पिशितप्रियः इति जित्यपर्यायकरः बलः अत्र रेवतीप्रियः रेवतीरमणः बलरामस्य रेवतीधवः रेवतीपतिः एवं प्रकारेण एतादृशानि नामानि सर्वाण्यपि बलरामस्य पर्यायपदानि भवन्ति एवं वृषाद्यादिः ध्वजाद्यान्तः स्मरः स्मरः इत्युक्ते मन्मथः मीनकेतुः जशध्वजः मकरध्वजः अण्डजपताकः पाठीनकेतुः एतानि सर्वाण्यपि पदानि मन्मथस्य पर्यायपदत्वेन दृश्यन्ते एवं तामरस पर्यायवती भवति बिसनि कमलिनी पद्मिनी पंकजिनी सरोजिनी एवं प्रकारेण अत्र दृश्यन्ते एवं दिनपर्यायकरः सूर्यः इदानीं दिनवाचकशब्दाः ये शब्दाः सन्ति तेषां पर्यायवाचकशब्दाः सर्वेपि सूर्यवाचकार्थे प्रयोक्तुं शक्नुमः अत्र पश्यन्तु दिवाकरः अहस्करः दिवसकरः दिनकरः एवं प्रकारेण दिनकरशब्दः अत्यन्त सुप्रसिद्धः शब्दः एवं देवपर्यायपतिः इन्द्रः देवपतिः सुरपतिः अनिमिषनाथः अमराधिपः एवं देहपर्यायभवः सुतः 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 नाम पुत्रः इत्यर्थः सन्तानापत्यविषये कायभवः शरीरभवः तनूभवः कायजः एतानि सर्वाण्यपि सुतशब्दार्थं सुत इति अर्थे प्रयुज्यन्ते एवं द्युपर्याय धुनी गंगा द्युनदी इतोपि गंगा द्यु आकाशगंगा इति वयं वदामः खलु व्योमतरङ्गिनी अम्बरधुनी इति धनपर्यायदायकः कुबेरः धनपतिः द्रव्यनाथः धनाधिपः वित्तनायकः एवं धीनामवर्जितः मूर्खः धीनामवर्जितः मूर्खः मुग्धः मूढः अप्राज्ञः मन्दः एवं
नागपर्यायारि मृगेन्द्रः मृगेन्द्रः नागपर्याय नागशब्दस्य गजः इत्यर्थः वर्तते सर्पः शब्दः वर्तते अत्र तु गज नाम गजः नागशब्दस्य गजवाचकः इतोपि नागारिः गजरिपुः वारणद्विट् द्विपवैरी एवं प्रकारेण एवं निशापर्यायवाचककरः चन्द्रः निशाकरः क्षणदाकरः रजनीकरः दोषाकरः एवं श्यामाकरः नक्तङ्करः एवं एते सर्वे पन्नगपर्यायवैरी गरुडः नागारिः अत्र नागशब्दः सर्पवाचकः नागारिः पन्नगरिपुः अहवैरी उरगद्विट् एवं प्रकारेण तत्र परिषत् पर्यायजं कलम् परिषत् पर्यायजं कलं पंकजं पंकजातं पंकोद्भवं कर्दमजन्म एतानि एवं पवन पर्याय पुत्रः हनुमान् पवमान पुत्रः पवनसुतः गन्धवाहन तनयः अनिलात्मजः एतानि पुष्प पर्याय शरः स्मरः नाम मन्मदः पुष्पबाणः अरविन्दम् अशोकं च च्यूतं च नवमल्लिकं नीलोत्पलं च पञ्चैते पञ्चबाणस्य सायकाः अनि एवं अमरकोशे तत्र पञ्चबाणाः भवन्ति मन्मथस्य इति तेषां नामानि निर्दिष्टानि वर्तन्ते अतः पुष्पबाणः यतोहि साधारणबाणाः न भवन्ति पुष्पबाणाः भवन्ति मन्मथस्य हस्ते कुसुमेषुः कुसुम ईशुः ईशुः नाम बाणः तत्र पुल्लशरः लतान्तमार्गणः एवं एवं पुष्पार्यायास्त्रः स्मरः एवं अस्त्र पुष्पबाणः प्रसूनशरः कुसुमधन्वा इत्येवं प्रकारेण एवं प्रस्थपर्यायवान् गिरिः सानुमान् तटवान् तटीवान् पार्श्ववान् एवं सर्व एतानि सर्वाण्यपि एते सर्वे शब्दाः गिरिपर्यायवाचक शब्दाः मनुष्यपर्यायः पतिः नृपः नरपतिः नृपतिः मर्त्यनाथः मानवेशः इति मयूरपर्यायपतिः गुहः मयूरपतिः केकीवल्लभः केकी अपि शब्दः केकी शब्दः वर्तते मयूरस्य अपरं नाम नीलकण्ठनाथः इतोपि कण्ठे नीलत्वम् विद्यते इति कृते नीलकण्ठः नीलकण्ठः इत्युक्ते शिवस्य नाम वर्तते एवं नीलकण्ठशब्दस्य मयूरः इत्यपि अर्थः विद्यते अतः मेघपर्यायपतः आकाशः मेघपतः जीमूतवर्त्मा वारदाध्वा वायुपतः इत्येवम् एवं रात्रिपर्यायचरः निशाचरः रात्रिचरः क्षणदाक्षरः नक्तञ्चरः दोषाचरः एवं लक्ष्मीपर्यायपतिः हरिः लक्ष्मीपतिः श्रीवल्लभः गोमिनी स्वामी इन्दिराधवः वायुपर्यायपतः आकाशः वायुपतः वातपतः इत्येवं प्रकारेण अत्र पश्यन्तु भवन्तः द्रष्टुं शक्यते वारिचरः वारधिः वार्पर्यायः अम्बुदिः वारधिः जलधिः अम्बुदिः एवम् एतानि सर्वाण्यपि तत्र समुद्रस्य नामानि वर्तन्ते एवम् अत्र पश्यन्तु वार्पर्यायोद्भवं पद्मं जलोद्भवं वार्युद्भवं वित्तपर्यायपतिः कुबेरः वित्तपतिः धनपतिः द्रव्यनाथः धनाधिपः विधिपर्याय पुत्रः विधि नाम ब्रह्म ब्रह्म पुत्रः अजसूनुः ब्रह्मनन्दनः वेदस्तनूजः एवं विशिष्टपर्यायपतिः जिनः जगत्पतिः लोकनाथः जगत्स्वामी शंपर्यायपतिः अम्बुदः शंपापतिः सौदामिनीपतिः तटित्सौदामनी विद्युच्चञ्चला चपलापि च इत्यमरकोशः अतः सौदामिनी तटित्पतिः क्षणरुचिपतिः एवं प्रकारेण शंकरः स्वर्गपर्यायपतिः देवपतिः सुरपतिः स्वर्गपतिः एवं प्रकारेण तत्र निर्दिष्टानि वर्तन्ते धनञ्जय नाममालायाम् अत्र एतेषां तत्र इतः पूर्वम् उक्त नियमानुसारेण एतादृशानां नूतनानां पदानां निर्माणं वयं कर्तुं शक्नुमः इति अत्र पश्यन्तु पदयोजनप्रक्रियाः पदसमृद्धिः एवं धनञ्जयेन सूचित पदयोजनप्रक्रिया अनुसृत्य विभिन्नपर्यायपदकोशेषु निर्दिष्टानि भूमिपर्यायपदानि स्वीकृत्य तेषां पदानां रुह पति धर इति पदैः संयोजनेन
नवीनपदानां संख्या इतोपि वर्धयितुं शक्यते। तेन भाषायां शब्दराशिः वर्धते। तेन भाषायाः व्यवहारः अथवा विनियोगः अधिकः भवति इति तत्र मम अभिप्रायः एषः। तत्र नाममाला, अमरकोशः, अत्र केचन कोशाः स्वीकृताः वर्तन्ते। तेषु कोशेषु निर्दिष्ट भूमिवाचकपर्यायपदानि सर्वाणि स्वीकृत्य रूहापतिधरा शब्दानां योजनेन कति भूमिवाचकपर्यायपदानि भवन्ति इति मया तत्र निर्दिष्टं मया एकं तत्र कार्यं कृतमस्ति। अत्र अग्रे द्रष्टुं शक्नुवन्ति भवन्तः। अत्र पश्यन्तु, मया स्वीकृताः कोशाः: नाममाला, धनञ्जय नाममाला; द्वितीयः कोशः अमरकोशः; तृतीयकोशः वैजयन्तीकोशः; चतुर्थकोशः यादवप्रकाशः; पंचमः शारदीयाख्यानमाला; हलायुधकोशः। एते षट् पर्यायरत्नमाला। एवं प्रकारेण 1 2 3 4 5 6 7 सप्तकोशाः स्वीकृताः। येषु कोशेषु निर्दिष्टानि भूमिपर्यायपदानि अत्र निर्दिश्यन्ते। पश्यन्तु एकवारम्। अत्र कति एवम् अत्र पश्यन्तु, नाममालायाम् इतः पूर्वम् उक्तम् अस्माभिः, अतः पुनः न पठ्यते। नाममालायां 27 भूमिवाचकपर्यायपदानि निर्दिष्टानि वर्तन्ते श्लोकद्वये। अत्र अमरकोशे भूमिर्भूम्ना भूर्भूमिरजलानन्ता रसा विश्वम्भरा स्थिरा धरा धरित्री धरणिः क्षोणित्या काश्यपी क्षितिः सर्वं साहा वसुमती वसुधोर्वी वसुन्धरा गोत्राकुः पृथिवी पृथ्वी क्ष्मामणिर्मेदिनी मही। एवं प्रकारेण श्लोकाः द्वितीयकाण्डे तत्र एते भूमिवाचकपर्यायपदानि निर्दिष्टानि वर्तन्ते अमरकोशे। इदानीं वैजयन्तीकोशे तत्र अयं च कोशः अत्यन्त बृहत्कायः। भूमिरुर्वी घनश्रेणी स्थगना गिरिकर्णिका क्षोणी सर्पभृता दक्षा कोक्ष्मा क्षान्ति क्षमा क्षरिः धरित्री धरणी धात्री भूतदात्री धरा स्थिरा वसुन्धरा वसुमती वसुधा विपुला रसा ग्मा विश्मा पृथिवी पृथ्वी हेमा सर्वं सहामयी अब्धिवस्त्रा नगधारा मेदिनीला गिरिस्तनी अचला कीलिनी पेरा बीजसू रत्नसू स्वसूः रत्नगर्भा काश्यपी भूः कुह्वर्यवन रुर्वरा इति भूमिकाण्डे एते श्लोकाः निर्दिष्टाः वर्तन्ते वैजयन्तीकोशानुसारं भूमिवाचकपर्यायपदानि। शारदीय आख्यानमाला: भूमिर्भू वसुधा पृथ्वी धरित्री धरणी धरा मही वसुन्धरा धात्री क्षोणी क्ष्मा मेदिनी क्षितिः विश्वम्भरा वसुमती स्थिरानन्ता अचला वनिः। एवं प्रकारेण शारदीय आख्यानमालायां निर्दिष्टाः वर्तन्ते भूमिवाचकपर्यायपदानि। इदानीं पश्यन्तु, हलायुधकोशे भूर्भूमिर्वसुधावनिर्वसुमती धात्री धरित्री धरा गोर्गोत्रा जगती रसा क्षितिरिला क्षोणी क्षमा क्षमाचला कुपृथिवी पृथिवी स्थिरा च धरणी विश्वम्भरा मेदिनी ज्ञानन्ता विपुला समुद्रवसना सर्वं सहोर्वी मही काश्यपी भूतदात्री च रत्नगर्भा वसुन्धरा धरा धरा च विज्ञेया तद्विशेषान्निबोधता। एवं प्रकारेण हलायुधकोशे निर्दिष्टाः वर्तन्ते। पर्याय रत्नमालायां भूमिर्भू पृथिवी पृथ्वी मेदिनी केवलं तत्र श्लोके एकस्मिन् श्लोके एव निर्दिष्टानि वर्तन्ते भूमिवाचकपदानि। एवं प्रकारेण एतेषु सप्तषु कोशेषु भूमिवाचकपर्यायपदानि पर्यायसम्बद्धश्लोकाः अस्माभिः दृष्टाः। इदानीम् अत्र पश्यन्तु, तेषां सर्वेषां पदानां सूची एकत्र निर्मिता वर्तते। अत्र पश्यन्तु, विविधकोशगतानां भूमिवाचकपर्यायपदाः। इतः पूर्वं श्लोकेषु यानि पदानि उक्तानि सन्ति तान्येव पदानि अत्र सूचीकृतानि वर्तन्ते। अवनिः, अत्र पश्यन्तु, भवन्तः पठितुं शक्नुवन्ति। अवनिः, इला इति नाममाला, अमरकोशः, वैजयन्ती, शारदीय, हलायुधकोशः, पर्यायरत्नम्। अत्र एतानि सर्वाणि पदानि निर्दिष्टानि वर्तन्ते। अत्र पश्यन्तु भवन्तः।
पठन्ति खलु क्ष्मा गोत्रा क्षमा क्षोणी क्ष्मा भूः एवम् अत्र पश्यन्तु पुनः धरित्री इतोपि द्वितीयं पत्रमिदं तत्र कानि पदानि निर्दिष्टानि वर्तन्ते अत्र वैजयन्तीकोशे शारदीय आख्यानमालायाम् एवं फलायुधकोशे अधिकानि पदानि निर्दिष्टानि वर्तन्ते अत्र पश्यन्तु भूतदात्री वसुधा वसुधा एवम् इतोपि अत्र पश्यन्तु वैजयन्तीकोशः शारदीय नामाख्यान हलायुधकोशः एवं प्रकारेण एतेषु त्रिषु कोशेषु अधिकानि अत्यधिकानि पदानि निर्दिष्टानि सन्ति अत्र पश्यन्तु पुनः यतोहि रिपिटेशन् यतोहि ये भूमिवाचकपर्यायपदानि तत्र इदानीं षट्कोशाः स्वीकृताः खलु अस्माभिः तत्र कथं समानानि पदानि वर्तन्ते अचल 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 इति चतुर्षु कोशेषु समानः अनन्ता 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 त्रिषु अब्धिवस्त्र एकस्मिन् कोशे एव वर्तते अवनिः इत्येवं प्रकारेण अत्र सूची कृता वर्तते अत्र पश्यन्तु इला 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 उर्वरा उर्वी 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 काश्यपि एवं प्रकारेण तत्र तत्र साम्यं कथं केषु कोशेषु साम्यं विद्यते पदानां विषये इति दर्शितमत्र अस्मिन् कोष्ठके अत्र भवन्तः द्रष्टुं शक्नुवन्ति इदानीं पश्यन्तु 17th वन् क्ष्मा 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 षट्सु कोशेषु एषः शब्दः वर्तते क्षोणी शब्दः सर्वेषु कोशेषु वर्तते क्षितिशब्दः सर्वेषु कोशेषु वर्तते क्षान्तिशब्दः एकस्मिन् कोशे विद्यते क्षरिशब्दः एकस्मिन् एवं कुम्भिनी एकस्मिन् एव वर्तते कीलिनी एकस्मिन् एव वर्तते उर्वरा कोशद्वये अब्धिवस्त्र एकस्मिन् एव कोशे एवं गह्वरी एकः गिरिकर्णिका गिरिस्तनी गो गौः गौः त्रिषु कोशेषु गोत्रा गोत्रा जगति दक्षा दक्षा इति एकस्मिन् कोशे एव दृश्यते धरा इति शब्दः सर्वेषु कोशेषु दृश्यते धरा धरा इति कोशे कोशद्वये एवं धरित्री शब्दः अत्यंत प्रसिद्ध शब्दः खलु अतः कोशेषु सर्वेषु कोशेषु दृश्यते धात्री शब्दः एवं प्रकारेण अत्र पश्यन्तु पृथ्वी शब्दः यतोहि पृथ्वी अत्यंत प्रसिद्धः शब्दः वर्तते अतः पृथ्वी शब्दः सर्वेषु कोशेषु विद्यते सप्तषु कोशेषु एवं पृथ्वी पृथिवी पृथ्वी विस्तारः शब्दविस्तारः जातः बीजसूः इति एकस्मिन् कोशे तेरा इति एकस्मिन् कोशे भूः एकस्मिन् कोशे तत्र महिः एकस्मिन् कोशे मेदिनी प्रसिद्ध शब्दः अतः मेदिनी कोशः सर्वेषु कोशेषु दृश्यते अनन्तरं रसा इतोपि एते शब्दाः रसा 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 इति वसुन्धरा वसुधा वसुमती विपुला विश्वा विश्वम्भरा अत्र भवन्तः पश्यन्तु अत्र एवं प्रकारेण 61 शब्दाः अत्र पश्यन्तु परिशीलयन्तु भवन्तः अत्र अस्माभिः ये कोशाः स्वीकृताः वर्तन्ते तेषां कोशानां शब्दावली एवं प्रकारेण निर्मिता वर्तते आहत्य षण्णां सप्त कोशाः सन्ति खलु सप्त षट् कोशाः षट्कोशानां सर्वेषां भूमिगत पर्यायवाचक शब्दानाम् अनुशीलनेन अस्माकं सिद्ध्यति एवं प्रकारेण कोष्ठनिर्माणेन षष्टि एकषष्टि भूमिवाचक शब्दाः सन्ति इति ज्ञायते केवलं षट्कोशाः एव स्वीकृताः षष्टि वाचक शब्द एकषष्टि शब्दाः अत्र दृष्टाः मया अस्माभिः पश्यन्तु अत्र नाममाला एवं अत्र एकषष्टितम संख्याकानि इति ज्ञायते एतेषां पदानां पतिशब्दसंयोजनेन राजवाचकशब्दाः इदानीं नाममालायां 27 संख्याकानि पदानि निर्दिष्टानि वर्तन्ते इदानीं एकषष्टि संख्याकानि पदानि अस्माकं दृश्यन्ते
इदं विविधश्लोकानाम् अवलोकनेन कोशानाम् अवलोकनेन अतः एकषष्टि भूमिवाचकपर्यायपदानि निष्पन्नानि सन्ति। इदानीम् इदानीम् एकषष्टिशब्दानां पतिशब्द संयोजनेन एकषष्टि राजवाचकशब्दाः, एकषष्टि पर्वतवाचकशब्दाः, एकषष्टि वृक्षवाचकशब्दाः निष्पन्नानि सन्ति। इदानीं केवलम् अत्र षट्कोशाः एव स्वीकृताः सन्ति। एवं प्रकारेण एतादृशनियमम् अनुसृत्य इदानीम् एकषष्टि आहत्य पश्यन्तु, एकषष्टि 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 एवं प्रकारेण 61 शब्दाः पर्वतवाचकशब्दाः, नृपवाचक राजवाचकशब्दाः, पर्वतवाचक वृक्षवाचकशब्दाः इदानीं निष्पन्नाः सन्ति। एवं प्रकारेण क्रियते चेत् इतोपि बहवः कोशाः सन्ति। तेषां सर्वेषां कोशगतानि पदानि सर्वाणि भूमि पर्यायवाचकानि पदानि सर्वाणि स्वीकृत्य एवं क्रियते चेत् तर्हि तत्र कियन्ति यदि एतेषां नाम तादृशसङ्ख्यां वक्तुं वयं न शक्नुमः। अतः एवं प्रकारेण एतादृशविधानेन अस्माकं पदसम्पत् वर्धते। पदसम्पत् अस्माकम् अत्यन्तं पदसम्पदः वृद्धिः भवति इति अत्र पश्यन्तु। एतावत्पर्यन्तम् एवं भूमिवाचकपर्यायशब्दाः नाममालायां 27 निर्दिष्टाः सन्ति। तेषां सर्वेषां शब्दानां पति रुह धरवाचकशब्दयोजनेन अस्माकं राज तत्र पर्वत वृक्षवाचकशब्दाः निष्पन्नाः अभवन्। एवं प्रकारेण विविधकोशानां दर्शनेन एकषष्टि शब्दाः राजवाचकशब्दाः, एकषष्टि वृक्षवाचकशब्दाः, एकषष्टि पर्वतवाचकशब्दाः सर्वेपि निष्पन्नाः अभवन् इति एकः विषयः ज्ञातः। द्वितीयविषयः वर्तते अत्र। इदानीं प्राथमिकं पदं प्रथमं पदम् अस्माभिः स्वीकृत्य एवं प्रकारेण कृतमस्ति। इदानीं संयोजकपदस्थानेषु संयोजकानि पदानि धरा रुह पति इति एतानि त्रीणि पदानि निर्दिष्टानि सन्ति नाममालायां। किन्तु एतेषामपि पर्यायपदं यदि वयं स्वीकुर्मः तर्हि इतोपि पदसङ्ख्या वर्धते। एवं कृत्वा क्रियते चेत् अत्र पश्यन्तु। धरशब्दस्य भूमिपर्यायं जह इति पदसंयोजनेन पर्वतवाचक नूतनपदानि भवन्ति। अत्र पश्यन्तु। भूधरः धरशब्दस्य इदानीं पूर्वं धरशब्दः निर्दिष्टः। धरशब्दस्य पर्यायवाचकः अत्र निर्दिष्टः वर्तते जह इति। भूमिजः, भूजः, पृथिवीजः, पृथ्वीजः एवं प्रकारेण सन्ति। अत्र एवं भव, इतोपि भव इत्युक्ते अपि समानार्थकमेव। भवशब्दस्य संयोजनेन वृक्षवाचकं भूमिभवः, भूभवः, पृथ्वीभवः, पृथ्वीभवः, गह्वरीभवः इत्येवं प्रकारेण। एवं प्रकारेण तत्र पतिशब्दस्य नाथ इति पर्यायपदं बहूनि पर्यायपदानि वर्तन्ते खलु पतिशब्दस्य। अतः भूमिनाथः, भूनाथः, पृथ्वीनाथः, पृथ्वीनाथः, गह्वरीनाथः, मेदिनीनाथः, महीनाथः एवं प्रकारेण। एवं अधिपः, धवः, भर्ता, स्वामी इत्यादीनि बहूनि पर्यायपदानि वर्तन्ते। अतः भूमिपर्यायपदानाम् एवं भृत् इति पर्यायवाचकशब्देन पर्वतवाचकानि भूमिभृत्, भूभृत्, पृथ्वीभृत्, पृथ्वीभृत् एवं प्रकारेण आगच्छन्ति। एवं पर्यायवाचक शब्दसंयोजनेन अत्र नूतनपदानि आविष्क्रियन्ते। एवं प्रकारेण धनञ्जयनाममालायां निर्दिष्ट पदनिष्पादन कलाम् आधारीकृत्य कथं कृतम् एवं प्रकारेण क्रियते चेत् तर्हि अस्माकं एवं तत्र संस्कृतभाषायां सम्पदः महत्त्वं वक्तुं न शक्नुमः। एवं तत्र एतादृशप्रक्रियाणाम् आधारेण इतोपि तत्र पदानां संख्या
वर्धते इति तत्र वक्तुं शक्नुमः। एवं प्रकारेण संस्कृतभाषायाः महत्त्वं वैशिष्ट्यं कोशानां तत्र संख्या कोशानां महत्त्वं कोशनिर्माणकाराणां महत्त्वं एवं प्रकारेण एतादृशविषयाः ज्ञायन्ते अस्माकम्। अतः एवम् एषः तत्र प्रयत्नः भवतां पुरस्तात् उपस्थापितं वर्तते। एषा क्रिया इति नाम एवं व्याकरणानुसारं तत्र समास विषयेषु नूतनपदानां समासाधारेण अपि नूतनपदानि निर्मीयन्ते। एवं तत्र अस्माकम् उपसर्गाः सन्ति। उपसर्गाः प्रापराप इति 22 उपसर्गाणाम् आधारेण अपि तत्र नूतनपदानां निर्माणं कर्तुं शक्नुमः। एवं प्रकारेण तत्र अन्याः प्रक्रियाः अपि सन्ति। यद्यपि सन्ति तथापि अहं केवलं धनञ्जयनाममात्रम् आधारीकृत्य एव तेन निर्दिष्ट सर् धनञ्जयनाममालायां निर्दिष्ट विधानम् आधारीकृत्य एव एतत् सर्वं भवतां पुरस्तात् वर्तते। एवं विभिन्नकोशाः ये सन्ति तत्र नूतनतया यद् भवन्ति तर्हि अहं किञ्चित् प्रयत्नं कृतवान्। विभिन्नकोशेषु रामनारायण विभिन्नकोशेषु निर्दिष्टपदानि स्वीकृत्य एकत्रीकृत्य अत्र भवतां दर्शितं वर्तते। अतः एनम् अवसरं दत्तवद्भ्यः रामनारायण महोदयेभ्यः एतावत्पर्यन्तम् अत्यन्तश्रद्धया श्रुतवद्भ्यः भवद्भ्यः श्रोतृभ्यः महोदयः इतोपि एकं स्लैड् अस्ति खलु अन्तिमं 40 तमं समाप्तं 40 स्लैड् अस्ति एकं केवलं सूची एव सर ग्रन्थसूची एव तत्र भवद्भ्यः सर्वेभ्यः काप्तज्ञं विनिवेदयन् विरमामि। नमो नमः। यदि एकेपि प्रश्नाः सन्ति चेत् प्रष्टुमर्हन्ति। यथाशक्ति यथामति अहम् उत्तरं दातुं प्रयतिष्ये। Anybody wants to ask any questions, please feel free. Dear participants, ये केपि प्रश्नं कर्तुं शक्नुवन्ति इच्छन्ति शक्नुवन्ति। दीपक भट्ट एकः प्रश्नः अस्ति। तत्र गिरिस्तनी इति पदं प्रयुक्तं नाम तत्र गिरिः इति एकं पदं स्तनः इति एकं पदं गिरिस्तनी भूमिः इत्यर्थः लभ्यते। संशयः नास्ति किन्तु एवं दर्शनाय केवलपदस्यैव योजना कर्तव्या वा समस्तपदस्यापि योजना कर्तुं शक्यते वा इति। समस्तं पदं नाम समासभूयिष्ठं पदम्। उदाहरणार्थं गिरिस्तनी इत्यस्य स्थाने गिरिपयोधरा इति। पयोधरः नाम स्तनः। एवं मेघः उभयत्रापि प्रयुज्यते गिरिपयोधरः इति। एवं तत्र पदप्रयोगेण प्रायः संशयोऽपि अधिकः जायते इति मम अभिप्रायः। तत्र भवन्तः किं वदन्ति? सत्यं महोदय। यतोहि तत्र नाम एतादृशपदानाम् आवश्यकता अस्माकं तत्र कवितानिर्माणे काव्यनिर्माणे अस्माकम् अत्यन्तम् उपयोगाय भवति इति तत्र नास्ति सन्देहः। किन्तु सन्दर्भं तत्र कथं प्रयोक्तव्यम् इति तत्र प्रयोक्तुः आधारेण तत्र शब्दसाधुत्वम् इत्यादि विषयान् सर्वान् दृष्ट्वा एव प्रयोक्तव्यं भवति। तत्र साधुर्भवति वा इति विचारः अपि कर्तव्यः। किन्तु एवं एषा प्रक्रिया दर्शिता वर्तते। सर्वाणि पदानि तत्र योग्यानि भवन्ति वा न वा इति किञ्चित् विचारणीयम्। अस्माभिः अवश्यं विचारणीयं। तद् दृष्ट्वा सर्वं विचार्य एव तत्र प्रयोगः कर्तव्यः इति तत्र नास्ति सन्देहः। यतोहि एतादृशानां बहूनां पदानां निर्मितिः किमर्थं नाम काव्यनिर्माणे अस्माकम् अत्यन्तम् उपयोगकराय भवति। यतोहि तत्र छन्दोबद्ध तत्र पद्यनिर्माणविषये विविधानां तत्र वृत्तानां विषये विभिन्न शब्दाः इतोपि त्र्यक्षरगतपदं चतुरक्षरपदम् इत्यादि इत्येतेषां पदानाम् आवश्यकता अस्माकं भिन्न छन्दस्सु अस्माकम् अत्यन्तम् उपयोगाय भवन्ति इति तत्र यतोहि तत्र सर्वं विचार्य एव करणीयम्। यतोहि साधुत्वं विचार्य एव करणीयम्। धन्यवादः। मम अभिप्रायस्तु
समस्तपदस्य योजना कर्तुं न शक्यते इति मम अभिप्रायः। समस्तपदं केवलं पदं भवति चेत् कर्तुं शक्यते। गिरिस्तनी इत्यत्र तु गिरिः स्तनः इति पदद्वयमेव वर्तते। स्तनः इति केवलं पदं। गिरि हरिः ओम्। कर्तनं जायमानं स्यात् तत्र तेषां ध्वनिः आगता पुनः जयन् अभवत्। अस्तु सर्, धन्यवादः। सर् म्यूट् मध्ये अन्म्यूट् कुर्वन्तु, अन्म्यूट् वदन्तु। अहं कृतवान्। हरिः ओम्। तदेव यदि समासः भवति तर्हि प्रायः पदयोजना तथा कर्तुं न शक्यते इति मम अभिप्रायः। कुतः इति किं कारणम् इति चेत् क्ष्माभृत् भूभृत् इत्यादिकम् उक्तं। वस्तुतः तत्र भृत् इति न पदम्, क्ष्मां बिभर्ति इति क्ष्माभृत्, भुवं बिभर्ति इति भूभृत्। योजना कर्तुं प्रायः न शक्यते, केवलस्य पदस्य योजना कर्तुं शक्यते इति मम अभिप्रायः। धन्यवादाः। Divine Flower, any questions, please? Amma, Divine Flower, what is your actual name? Raji. Raji, any questions, please? Sachin, any question? ये केपि प्रश्नं कर्तुं शक्नुवन्ति? ये सन्देहः प्रष्टुं शक्नुवन्ति? प्रश्नं नास्ति महोदय, समीचीनं जातं सर्वम्। अस्तु। इतरः दीपक महोदय अन्यत् किमपि अस्ति? नास्ति, केवलं विनोदार्थं प्रश्नः पृष्टः, संशयः न। मनोहर सर, धन्यवादः। अस्तु, तर्हि इतोपि प्रश्नाः न सन्ति तर्हि समापयामः। महोदय प्रश्नः नास्ति, बहु सम्यक् भाषणं कुर्वन्तः। केपि किमपि वक्तुं शक्नुवन्ति, प्रशंसा न चेत् अन्यत् किमपि क्रिटिसिजम् किमपि स्यात् अवश्यं चेत् वक्तुं शक्नुवन्ति। किमपि अभिप्रायं प्रकटयितुं शक्नुवन्ति। सर्वे स्वेच्छा अस्ति, कुर्वन्तु कृपया मनसि निधाय।